అందరికీ నమస్కారం. మన యాదాద్రి యూట్యూబ్ ఛానల్కి స్వాగతం, సుస్వాగతం. ఈరోజు మహాశివరాత్రి సందర్భంగా మా కాలనీలో ఉన్న పిల్లలందరూ కలిసి శివుడికి అభిషేకం చేసుకుంటున్నాం. అందరికీ నమస్కారం. ఈరోజు అందరం శివుడు పూజ చేసుకుంటున్నాం. उमामहेश्वर सांब सदाशिवदेवताभ्यो नमः. ध्यानं समर्पयामि. अधः स्नानम्. ओम आपोहिष्टामयो भुवः तानभूर्चे दधातनः महेरणाय चक्षसे यो वश्वतमो रसः तस्य भाजयते हनः उशतीर्व मातरः तस्मारङ्गमामवो यस्य क्षयाय जिन्वदा आपो जनयधाचनः शुद्धोदकेन स्नानं समर्पयामि तदङ्गत्वेन पञ्चामृतस्नानम् आप्यायस्व समेतु ते विश्वतः सोमवृष्णियम् भवावाजस्स संगते क्षीरेण स्नापयित्वा दधि. ओम दधिक्रावर्णो अकार्षं जिष्णोरस्वस्य वाजिनः सुरभिनो मुखाकरतु प्रणायोगुंशितारिषतो इति दधिना स्नापयित्वा. ओम शुक्रमसि ज्योतिरसि तेजोसि देवो वः सवितात्पुनाः त्वच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः इति आज्येन स्नापयित्वा. ओम मधुवाता अतायते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्त्वोषधीः मधुनक्तमुतोषसि मधुमत्पाद्धीवगुम्रजः मधुज्जौरस्तु नः पिता मधुमानो वनस्पतिर्मधुमागुम् अस्तु सूर्यः माद्वीर्गावो भवन्तु नः मधुना स्नापयित्वा. ओम स्वाधुपवस्व दिव्याय जन्मने स्वाधुरिन्द्राय सुहवेतु नाम्ने स्वाधुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमागुम् अधाभ्यः ता शर्करा स्नापयित्वा. ओम नमो भगवते रुद्राय. ओम नमस्ते रुद्रमञ्जवउतोत इषवे नमः. नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः. यात इषु शिवतमा शिवं बभूवते धनुः शिवा शरव्या यातवतया नो रुद्रमृडया याते रुद्रः शिवा तनोरघोरा पापकाशिनी तया नस्तनुवाशन्तमया गिरिशन्ताभिचाकशीः यामिषं गिरिशन्तहस्ते बिभरिषस्तवे शिवाङ्गिरित्रतां कुरु माहि पुंसीः पुरुषं जगतो शिवेन वचसा त्वा गिरिशाच्चावधामसि यथा नः सर्वमिज्जगत यक्ष्मगुं सुमना असतो अद्य वोचदधिवक्ता प्रथमो दैव्योऽभिषको अहीगुश्च सर्वाञ्जम्भयन् सर्वाश्च यातु धान्यः असव्यस्ताम्रो अरुण उत बभ्रुः मङ्गलः ये चेमागुं रुद्राभितो दिक्षश्रिता सहस्रशो वैशाखं हेड ईमहे असव्यो वसर्पतिनीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्यः उतैनं विश्वा भूतानि सदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अधो ये अस्य सत्त्वानोऽहं तेभ्यो करं नमः प्रमुञ्च धन्वनस्त्वामुभयोरात्नियोर्जां याश्च ते हस्तैषवपराता भगवो वपा अवतच्च धनुस्त्वगुं सहस्राक्षशते शुधे निशीर्य शल्यानां मुखा शिवो नः सुमना भवा विध्यं धनुः कपर्दिनो विशल्यो बाणवागुं मुता अनेशन्नस्येशव आभुरस्यानि शङ्गदिः या ते हेतिर्मेढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमा यक्ष्मया परिभुजा
नमस्ते अस्त्वायुधायानातताय धृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्त विश्वतः अधोयायिषुधिस्तवारे अस्मिन्निधेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महा देवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्विषीमते पथीनां पतये नमो नमो बब्लुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेच्यै जगतां पतये नमो नमो रुद्राय तथा विनेक्षेत्राणां पतये नमो नमः सूताय हञ्चाय वनानां पतये नमो नमः रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृतायौषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृष्णवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय निव्याधिन अव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिने स्तेनानां पतये नमो नमो निषङ्गिनै शुद्धिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः श्रुकाविभ्यो जिगागुं सद्भ्यो मुष्णदां पतये नमो नमो सिमद्भ्यो नक्तं चरभ्य प्रकृन्तानां पतये नमो नमो वृष्णीशिने गिरिचराय कुलुञ्चानां पतये नमो नमः इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृयद्भ्यश्च वो नमो नमो सद्यो विद्यभ्यश्च वो नमो नमः आसीनेभ्यः शयानेभ्यश्च वो नमो नमो स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः नम आव्याधिनेभ्यो विविध्यन्तीभ्यश्च वो नमो नमः गणाभ्यस्त्रुगुंहतीभ्यश्च वो नमो नमो गृह्सेभ्यो गृह्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यः रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षेत्रुभ्यः संग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निशातेभ्यश्च वो नमो नमो इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयुभ्यश्वनिभ्यश्च वो नमो नमश्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कवर्धिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च विभिष्टाय च नमो मेढुष्टमाय च यशुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वरसीयसे च नमो वृद्धाय च संवृद्वने च नमो अग्र्याय च प्रथमाय च नम आशवे च जिराय च नम शीघ्रियाय च शीभ्याय च नम ऊर्म्याय च वस्वन्याय च नम स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नम पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भ्याय च नमो जगन्याय च बुध्नियाय च नम सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नम वर्वर्याय च खल्याय च नम श्लोक्याय च अवसान्याय च नमो वन्याय च कक्षाय च नम स्रवाय च प्रतिस्रवाय च नम आशुषेनाय च शुरधाय च नमः शूराय च विन्धते च नमो वर्मिणे च वरोधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो धूताय च प्रहिताय च नमो निषङ्गिने
चेषु धिमते च नमस्तीक्ष्णे शवे च युधिने च नमस्वायुधाय च सुधन्वने च नमः श्रुत्याय च भच्याय च नमः काच्याय च नैप्याय च नमः सूज्याय च सरस्याय च नमो राज्याय च वैशिन्ताय च नमः कूप्याय च वच्याय च नमो वर्षाय च वर्षाय च नमो मेघ्याय च विद्युच्चाय च नमः ईद्रियाय च तप्याय च नमो